श्रीमोहिनीराजस्तोत्रम् ध्यायेन्मोहिनीरूपिणीं भगवतीं सूर्याद्युतां गद्युतीं दिव्याम्भूषणभूषिताम्बरकरां पीताम्बरीं सुन्दरीं पीयूषां निजकुम्भहस्तकमलां नारायणी शोभनां भक्तानां प्रवरातटे स्थितिकरां श्री इष्टदान्योत्सुकाम् उद्यद्भानुसहस्रदीपवपुषां जाम्बूनदालं कृतां ब्रह्मेन्द्रादिसुरः स्वमौलिमुनिभिर्नीराजनं श्रीपदां भक्ताभीष्टफलप्रदां च दधतीं हस्तैश्चतुर्भिर्घटं शङ्खचक्रमसिञ्चराहुमथिनीं ध्यायेत् सदा मोहिनीं कान्ते कामिनि कालरात्रकमले कारुण्यपूर्णे कले मायामोहिनि मङ्गले मधुहरे महालयै मान्त्रके भर्गे भानि भवानि भक्तिसुरभिर्भाग्यैकलब्धे भये वन्दे विश्वस्रजे विघन्तुदहरे वन्दे विधे वैष्णवीं कल्हारोत्पलकैरवाम्बुजदलन् माकन्दसन्मञ्जरे कान्दण्डं करपङ्कजेन पधर्ते पुण्ड्रेक्षुदण्डोद्भवं सौवर्णाङ्कुशपाशपाणिवरुणा मारक्तवस्त्रावृताम् अम्बामम्बुजसन्निभां त्रिनयनां चन्द्रार्धचूडां भजेत् लक्ष्मीशोभितवामभागममलां सिंहासने सुन्दरं सव्यं चक्रधरं च निर्भयकरं वामेन चापुम्बरं सर्पाधीशकृतान्तपत्रममलां त्र्यक्षां विषष्टोज्ज्वलं वन्दे देवमुनीन्द्रवान्दिवपदं लक्ष्मीनृसिंहं भजेत् असतविषमघ्निं भावगम्यं प्रपन्नाम् अमृतममरवर्योनासि यस्सिन्धुमाभ्यं कपटयुवतिवेषो मोहयं यः सुरारीं तमहमुपस्रवानां कामपूरन्नतोऽस्मि तप्तस्वर्णविभां शशाङ्कमुकुटां वन्दे चतुर्भिर्करैः बिभ्राणामसि पात्रशूलडमरून् श्रींहालसां शाम्भवीं भक्ताभीष्टकराम्बुजेन्द्रदिपरां श्रीखड्गराजेश्वरीं गङ्गाराधिं पादुकां प्रणमतां दारिद्र्यविध्वंसिनीं शङ्खचक्रगदायुक्तां वामहस्ते कुकुपिकां पादाभ्यां राहुदैत्यानां देवीं त्रैलोक्यमोहिनीं मोहिनी मोहनार्थाय मोहिनी मोहनाप्रिये मोहिनी तारणार्थाय मोहिनी राजते नमः महालये महादुर्गे महाघोरपराक्रमे निवारये महादुःख पाहि मां करुणेश्वरे क्षेत्रं वै निधिवासनाम कथितं तत्रैव देवः सदा स्त्रीरूपं धृतवां दिवौकहिते लोकः सदा पूज्यते नेपथ्यं मुकुटं च भौतिकफलं भक्त्या सदा धार्यते वामाङ्गे महालसा विभूषणयुता तस्मै नमो वैष्णवे ध्यायेन्मोहिनीरूपिणीं भगवतीं सूर्याद्युतां गद्युतीं दिव्याम्भूषणभूषिताम्बरकरां पीताम्बरीं सुन्दरीं पीयूषां निजकुम्भहस्तकमलां नारायणी शोभनां भक्तानां प्रवरातटे स्थितिकरां श्री इष्टदान्योत्सुकाम् उद्यद्भानुसहस्रदीपवपुषां जाम्बूनदालं कृतां ब्रह्मेन्द्रादिसुरः स्वमौलिमुनिभिर्नीराजनं श्रीपदां भक्ताभीष्टफलप्रदां च दधतीं हस्तैश्चतुर्भिर्घटं शङ्खचक्रमसिञ्चराहुमथिनीं ध्यायेत् सदा मोहिनीं कान्ते कामिनि कालरात्रकमले कारुण्यपूर्णे कले मायामोहिनि मङ्गले मधुहरे
महालयै मान्त्रके भर्गे भानि भवानि भक्तिसुरभिर्भाग्यैकलब्धे भये वन्दे विश्वस्रजे विघन्तुदहरे वन्दे विधे वैष्णवीं कल्हारोत्पलकैरवाम्बुजदलन् माकन्दसन्मञ्जरे कान्दण्डं करपङ्कजेन पधर्ते पुण्ड्रेक्षुदण्डोद्भवम् सौवर्णाङ्कुशपाशपाणिवरुणा मारक्तवस्त्रावृताम् अम्बामम्बुजसन्निभां त्रिनयनां चन्द्रार्धचूडां भजेत् लक्ष्मीशोभितवामभागममलां सिंहासने सुन्दरं सव्यं चक्रधरं च निर्भयकरं वामेन चापुम्बरं सर्पाधीशकृतान्तपत्रममलां त्र्यक्षां विषष्टोज्ज्वलं वन्दे देवमुनीन्द्रवान्दिवपदं लक्ष्मीन्द्रसिंहं भजेत् असतविषमघ्निं भावगम्यं प्रपन्नाम् अमृतममरवर्योनासि यस्सिन्धुमाभ्यं कपटयुवतिवेषो मोहयं यः सुरारीं तमहमुपस्रवानां कामपूरन्नतोऽस्मि तप्तस्वर्णविभां शशाङ्कमुकुटां वन्दे चतुर्भिर्करैः बिभ्राणामसि पात्रशूलडमरून् श्रींहालसां शाम्भवीं भक्ताभीष्टकराम्बुजेन्द्रदिपरां श्रीखड्गराजेश्वरीं गङ्गाराधिं पादुकां प्रणमतां दारिद्र्यविध्वंसिनीं शङ्खचक्रगदायुक्तां वामहस्ते कुकुपिकां पादाभ्यां राहुदैत्यानां देवीं त्रैलोक्यमोहिनीं मोहिनी मोहनार्थाय मोहिनी मोहनाप्रिये मोहिनी तारणार्थाय मोहिनी राजते नमः महालये महादुर्गे महाघोरपराक्रमे निवारये महादुःख पाहि मां करुणेश्वरे क्षेत्रं वै निधिवासनामकथितं तत्रैव देवः सदा स्त्रीरूपं धृतवां दिवौकहिते लोकः सदा पूज्यते नेपथ्यं मुकुटं च भौतिकफलं भक्त्या सदा धार्यते वामाङ्गे महालसा विभूषणयुता तस्मै नमो वैष्णवे ध्यायेन्मोहिनीरूपिणीं भगवतीं सूर्याद्युतां गद्युतीं दिव्याम्भूषणभूषिताम्बरकरां पीताम्बरीं सुन्दरीं पीयूषां निजकुम्भहस्तकमलां नारायणी शोभनां भक्तानां प्रवरातटे स्थितिकरां श्री इष्टदान्योत्सुकाम् उद्यद्भानुसहस्रदीपवपुषां जाम्बूनदालं कृतां ब्रह्मेन्द्रादिसुरः स्वमौलिमुनिभिर्नीराजनं श्रीपदां भक्ताभीष्टफलप्रदां च दधतीं हस्तैश्चतुर्भिर्घटं शङ्खचक्रमसिञ्चराहुमथिनीं ध्यायेत् सदा मोहिनीं कान्ते कामिनि कालरात्रकमले कारुण्यपूर्णे कले मायामोहिनि मङ्गले मधुहरे महालयै मान्त्रके भर्गे भानि भवानि भक्तिसुरभिर्भाग्यैकलब्धे भये वन्दे विश्वस्रजे विघन्तुदहरे वन्दे विधे वैष्णवीं कल्हारोत्पलकैरवाम्बुजदलन् माकन्दसन्मञ्जरे कान्दण्डं करपङ्कजेन पधर्ते पुण्ड्रेक्षुदण्डोद्भवम् सौवर्णाङ्कुशपाशपाणिवरुणा मारक्तवस्त्रावृताम् अम्बामम्बुजसन्निभां त्रिनयनां चन्द्रार्धचूडां भजेत् लक्ष्मीशोभितवामभागममलां सिंहासने सुन्दरं सव्यं चक्रधरं च निर्भयकरं वामेन चापुम्बरं सर्पाधीशकृतान्तपत्रममलां त्र्यक्षां विषष्टोज्ज्वलं वन्दे देवमुनीन्द्रवान्दिवपदं
लक्ष्मीनृसिंहं भजेत्। असतविषमग्निं भावगम्यं प्रपन्नाम् अमृतममरवर्यो नासियः कपटयुवतिवेषो मोहयं यः सुरारीं तमहमुपस्रवानां कामपूरन्नतोऽस्मि। तप्तस्वर्णविभां शशाङ्कमुकुटां वन्दे चतुरभिर्करैः बिभ्राणामसि पात्रशूलडमरून् श्रींहालसां शाम्भवीं भक्ताभीष्टकराम्बुजेन्द्रदिपरां श्रीखड्गराजेश्वरीं गङ्गाराधिन् पादुकां प्रणमतां दारिद्र्यविध्वंसिनीं शङ्खचक्रगदायुक्तां वामहस्ते कुकुपिकां पादाभ्यां राहुदैत्यानां देवीं त्रैलोक्यमोहिनीं मोहिनी मोहनार्थाय मोहिनी मोहनाप्रिये मोहिनी तारणार्थाय मोहिनी राजते नमः। महालये महादुर्गे महाघोरपराक्रमे निवारये महादुःख पाहि मां करुणेश्वरे। क्षेत्रं वै निधिवासनाम कथितं तत्रैव देवः सदा स्त्रीरूपं धृतवां दिवौकहिते लोकः सदा पूज्यते। नेपथ्यं मुकुटं च भौतिकफलं भक्त्या सदा धार्यते। वामाङ्गे महालसा विभूषणयुता तस्मै नमो वैष्णवे। ध्यायेन्मोहिनीरूपिणीं भगवतीं सूर्याद्युतां गद्युतीं दिव्याम्भूषणभूषिताम्बरकरां पीताम्बरीं सुन्दरीं पीयूषां निजकुम्भहस्तकमलां नारायणी शोभनां भक्तानां प्रवरातटे स्थितिकरां श्री इष्टदान्योत्सुकां उद्यद्भानुसहस्रदीपवपुषां जाम्बूनदालं कृतां ब्रह्मेन्द्रादिसुरः स्वमौलिमुनिभिर्नीराजनं श्रीपदां भक्ताभीष्टफलप्रदां च दधतीं हस्तैश्चतुर्भिर्घटं शङ्खचक्रमसिञ्च राहुमथिनीं ध्यायेत् सदा मोहिनीं कान्ते कामिनि कालरात्रकमले कारुण्यपूर्णे कले मायामोहिनि मङ्गले मधुहरे महालयै मान्त्रके भर्गे भानि भवानि भक्तिसुरभिर्भाग्यैकलब्धे भये वन्दे विश्वस्रजे विघन्तुदहरे वन्दे विधे वैष्णवीं कल्हारोत्पलकैरवाम्बुजदलन् माकन्दसन्मञ्जरे कान्दण्डं करपङ्कजेन पधर्ते पुण्ड्रेक्षुदण्डोद्भवम् सौवर्णाङ्कुशपाशपाणिवरुणा मारक्तवस्त्रावृताम् अम्बामम्बुजसन्निभां त्रिनयनां चन्द्रार्धचूडां भजेत् लक्ष्मीशोभितवामभागममलां सिंहासने सुन्दरं सव्यं चक्रधरं च निर्भयकरं वामेन चापुम्बरं सर्पाधीशकृतान्तपत्रममलां त्र्यक्षां विषष्टोज्ज्वलं वन्दे देवमुनीन्द्रवान्दिवपदं लक्ष्मीनृसिंहं भजेत्। असतविषमग्निं भावगम्यं प्रपन्नाम् अमृतममरवर्यो नासियः सिन्धुमाभ्यं कपटयुवतिवेषो मोहयं यः सुरारीं तमहमुपस्रवानां कामपूरन्नतोऽस्मि। तप्तस्वर्णविभां शशाङ्कमुकुटां वन्दे चतुर्भिर्करैः बिभ्राणामसि पात्रशूलडमरून् श्रींहालसां शाम्भवीं भक्ताभीष्टकराम्बुजेन्द्रदिपरां श्रीखड्गराजेश्वरीं गङ्गाराधिन् पादुकां प्रणमतां दारिद्र्यविध्वंसिनीं शङ्खचक्रगदायुक्तां वामहस्ते कुकुपिकां पादाभ्यां राहुदैत्यानां देवीं त्रैलोक्यमोहिनीं मोहिनी मोहनार्थाय मोहिनी मोहनाप्रिये मोहिनी तारणार्थाय मोहिनी राजते नमः।
महालये महादुर्गे महाघोरपराक्रमे निवारये महादुःख पाहि मां करुणेश्वरे। क्षेत्रं वै निधिवासनाम कथितं तत्रैव देवः सदा स्त्रीरूपं धृतवां दिवौकहिते लोकः सदा पूज्यते। नेपथ्यं मुकुटं च भौतिकफलं भक्त्या सदा धार्यते। वामाङ्गे महालसा विभूषणयुता तस्मै नमो वैष्णवे। ध्यायेन्मोहिनीरूपिणीं भगवतीं सूर्याद्युतां गद्युतीं दिव्याम्भूषणभूषिताम्बरकरां पीताम्बरीं सुन्दरीं पीयूषां निजकुम्भहस्तकमलां नारायणी शोभनां भक्तानां प्रवरातटे स्थितिकरां श्री इष्टदान्युत्सुकाम् उद्यद्भानुसहस्रदीपवपुषां जाम्बूनदालं कृतां ब्रह्मेन्द्रादिसुरः स्वमौलिमुनिभिर्नीराजनं श्रीपदां भक्ताभीष्टफलप्रदां च दधतीं हस्तैश्चतुर्भिर्घटं शङ्खचक्रमसिञ्चराहुमथिनीं ध्यायेत् सदा मोहिनीं। कान्ते कामिनि कालरात्रकमले कारुण्यपूर्णे कले मायामोहिनि मङ्गले मधुहरे महालयै मान्त्रके भर्गे भानि भवानि भक्तिसुरभिर्भाग्यैकलब्धे भये। वन्दे विश्वस्रजे विघन्तुदहरे वन्दे विधे वैष्णवीं। कल्हारोत्पलकैरवाम्बुजदलन् माकन्दसन्मञ्जरे कान्दण्डं करपङ्कजेन पधरते पुण्ड्रेक्षुदण्डोद्भवम् सौवर्णाङ्कुशपाशपाणिवरुणा मारक्तवस्त्रावृताम् अम्बामम्बुजसन्निभां त्रिनयनां चन्द्रार्धचूडां भजेत्। लक्ष्मीशोभितवामभागममलां सिंहासने सुन्दरं सव्यं चक्रधरं च निर्भयकरं वामेन चापुम्बरं सर्पाधीशकृतान्तपत्रममलां त्र्यक्षां विषष्टोज्ज्वलं वन्दे देवमुनीन्द्रवान्दिवपदं लक्ष्मीनृसिंहं भजेत्। असतविषमग्निं भावगम्यं प्रपन्नाम् अमृतममरवर्यो नासियः कपटयुवतिवेषो मोहयं यः सुरारीं तमहमुपस्रवानां कामपूरन्नतोऽस्मि। तप्तस्वर्णविभां शशाङ्कमुकुटां वन्दे चतुर्भिर्करैः बिभ्राणामसि पात्रशूलडमरून् श्रींहालसां शाम्भवीं भक्ताभीष्टकराम्बुजेन्द्रदिपरां श्रीखड्गराजेश्वरीं गङ्गाराधिं पादुकां प्रणमतां दारिद्र्यविध्वंसिनीं शङ्खचक्रगदायुक्तां वामहस्ते कुकुपिकां पादाभ्यां राहुदैत्यानां देवीं त्रैलोक्यमोहिनीं। मोहिनी मोहनार्थाय मोहिनी मोहनाप्रिये मोहिनी तारणार्थाय मोहिनी राजते नमः। महालये महादुर्गे महाघोरपराक्रमे निवारये महादुःख पाहि मां करुणेश्वरे। क्षेत्रं वै निधिवासनाम कथितं तत्रैव देवः सदा स्त्रीरूपं धृतवां दिवौकहिते लोकः सदा पूज्यते। नेपथ्यं मुकुटं च भौतिकफलं भक्त्या सदा धार्यते। वामाङ्गे महालसा विभूषणयुता तस्मै नमो वैष्णवे। ध्यायेन्मोहिनीरूपिणीं भगवतीं सूर्याद्युतां गद्युतीं दिव्याम्भूषणभूषिताम्बरकरां पीताम्बरीं सुन्दरीं पीयूषां निजकुम्भहस्तकमलां नारायणी शोभनां भक्तानां प्रवरातटे स्थितिकरां श्री इष्टदान्युत्सुकाम् उद्यद्भानुसहस्रदीपवपुषां जाम्बूनदालं कृतां
ब्रह्मेन्द्रादिसुरः स्वमौलिमुनिभिर्नीराजनं श्रीपदां भक्ताभीष्टफलप्रदां च दधतीं हस्तैश्चतुर्भिर्घटं शङ्खचक्रमसिञ्चराहुमथिनीं ध्यायेत् सदा मोहिनीं कान्ते कामिनि कालरात्रकमले कारुण्यपूर्णे कले मायामोहिनि मङ्गले मधुहरे महालयै मान्त्रके भर्गे भानि भवानि भक्तिसुरभिर्भाग्यैकलब्धे भये वन्दे विश्वस्रजे विघन्तुदहरे वन्दे विधे वैष्णवीं कल्हारोत्पलकैरवाम्बुजदलन् माकन्दसन्मञ्जरे कान्दण्डं करपङ्कजेन पधरते पुण्ड्रेक्षुदण्डोद्भवम् सौवर्णाङ्कुशपाशपाणिवरुणा मारक्तवस्त्रावृताम् अम्बामम्बुजसन्निभां त्रिनयनां चन्द्रार्धचूडां भजेत् लक्ष्मीशोभितवामभागममलां सिंहासने सुन्दरं सव्यं चक्रधरं च निर्भयकरं वामेन चापुम्बरं सर्पाधीशकृतान्तपत्रममलां त्र्यक्षां विषष्टोज्ज्वलं वन्दे देवमुनीन्द्रवान्दिवपदं लक्ष्मीनृसिंहं भजेत् असतविषमग्निं भावगम्यं प्रपन्नाम् अमृतममरवर्योनासि यस्सिन्धुमाभ्यं कपटयुवतिवेषो मोहयं यः सुरारीं तमहमुपस्रवानां कामपूरन्नतोऽस्मि तप्तस्वर्णविभां शशाङ्कमुकुटां वन्दे चतुर्भिर्करैः बिभ्राणामसि पात्रशूलडमरून् श्रींहालसां शाम्भवीं भक्ताभीष्टकराम्बुजेन्द्रदिपरां श्रीखड्गराजेश्वरीं गङ्गाराधिं पादुकां प्रणमतां दारिद्र्यविध्वंसिनीं शङ्खचक्रगदायुक्तां वामहस्ते कुकुपिकां पादाभ्यां राहुदैत्यानां देवीं त्रैलोक्यमोहिनीं मोहिनी मोहनार्थाय मोहिनी मोहनाप्रिये मोहिनी तारणार्थाय मोहिनी राजते नमः महालये महादुर्गे महाघोरपराक्रमे निवारये महादुःख पाहि मां करुणेश्वरे क्षेत्रं वै निधिवासनामकथितं तत्रैव देवः सदा स्त्रीरूपं धृतवां दिवौकहिते लोकः सदा पूज्यते नेपथ्यं मुकुटं च भौतिकफलं भक्त्या सदा धार्यते वामाङ्गे महालसा विभूषणयुता तस्मै नमो वैष्णवे ध्यायेन्मोहिनीरूपिणीं भगवतीं सूर्याद्युतां गद्युतीं दिव्याम्भूषणभूषिताम्बरकरां पीताम्बरीं सुन्दरीं पीयूषां निजकुम्भहस्तकमलां नारायणी शोभनां भक्तानां प्रवरातटे स्थितिकरां श्री इष्टदान्योत्सुकाम् उद्यद्भानुसहस्रदीपवपुषां जाम्बूनदालं कृतां ब्रह्मेन्द्रादिसुरः स्वमौलिमुनिभिर्नीराजनं श्रीपदां भक्ताभीष्टफलप्रदां च दधतीं हस्तैश्चतुर्भिर्घटं शङ्खचक्रमसिञ्चराहुमथिनीं ध्यायेत् सदा मोहिनीं कान्ते कामिनि कालरात्रकमले कारुण्यपूर्णे कले मायामोहिनि मङ्गले मधुहरे महालयै मान्त्रके भर्गे भानि भवानि भक्तिसुरभिर्भाग्यैकलब्धे भये वन्दे विश्वस्रजे विघन्तुदहरे वन्दे विधे वैष्णवीं कल्हारोत्पलकैरवाम्बुजदलन् माकन्दसन्मञ्जरे कान्दण्डं करपङ्कजेन पधरते पुण्ड्रेक्षुदण्डोद्भवम् सौवर्णाङ्कुशपाशपाणिवरुणा मारक्तवस्त्रावृताम्
अम्बामम्बुजसन्निभां त्रिनयनां चन्द्रार्धचूडां भजेत्। लक्ष्मीशोभितवामभागममलां सिंहासने सुन्दरं सव्यं चक्रधरं च निर्भयकरं वामेन चापुम्बरं सर्पाधीशकृतान्तपत्रममलां त्र्यक्षां विषष्टोज्ज्वलं वन्दे देवमुनीन्द्रवान्दिवपदं लक्ष्मीनृसिंहं भजेत्। असतविषमघ्निं भावगम्यं प्रपन्नाम् अमृतममरवर्योनासि यस्सिन्धुमाभ्यं कपटयुवतिवेषो मोहयं यः सुरारीं तमहमुपस्रवानां कामपूरन्नतोऽस्मि। तप्तस्वर्णविभां शशाङ्कमुकुटां वन्दे चतुर्भिर्करैः बिभ्राणामसि पात्रशूलडमरून् श्रींहालसां शाम्भवीं भक्ताभीष्टकराम्बुजेन्द्रदिपरां श्रीखड्गराजेश्वरीं गङ्गाराधिं पादुकां प्रणमतां दारिद्र्यविध्वंसिनीं शङ्खचक्रगदायुक्तां वामहस्ते कुकुपिकां पादाभ्यां राहुदैत्यानां देवीं त्रैलोक्यमोहिनीं मोहिनी मोहनार्थाय मोहिनी मोहनाप्रिये मोहिनी तारणार्थाय मोहिनी राजते नमः। महालये महादुर्गे महाघोरपराक्रमे निवारये महादुःख पाहि मां करुणेश्वरे। क्षेत्रं वैनिधिवासनाम कथितं तत्रैव देवः सदा स्त्रीरूपं धृतवां दिवौकहिते लोकः सदा पूज्यते। नेपथ्यं मुकुटं च भौतिकफलं भक्त्या सदा धार्यते। वामाङ्गे महालसा विभूषणयुता तस्मै नमो वैष्णवे। ध्यायेन्मोहिनीरूपिणीं भगवतीं सूर्याद्युतां गद्युतीं दिव्याम्भूषणभूषिताम्बरकरां पीताम्बरीं सुन्दरीं पीयूषां निजकुम्भहस्तकमलां नारायणी शोभनां भक्तानां प्रवरातटे स्थितिकरां श्री इष्टदान्योत्सुकाम् उद्यद्भानुसहस्रदीपवपुषां जाम्बूनदालं कृतां ब्रह्मेन्द्रादिसुरः स्वमौलिमुनिभिर्नीराजनं श्रीपदां भक्ताभीष्टफलप्रदां च दधतीं हस्तैश्चतुर्भिर्घटं शङ्खचक्रमसिञ्चराहुमथिनीं ध्यायेत् सदा मोहिनीं कान्ते कामिनि कालरात्रकमले कारुण्यपूर्णे कले मायामोहिनि मङ्गले मधुहरे महालयै मान्त्रके भर्गे भानि भवानि भक्तिसुरभिर्भाग्यैकलब्धे भये वन्दे विश्वस्रजे विघन्तुदहरे वन्दे विधे वैष्णवीं कल्हारोत्पलकैरवाम्बुजदलन् माकन्दसन्मञ्जरे कान्दण्डं करपङ्कजेन पधरते पुण्ड्रेक्षुदण्डोद्भवं सौवर्णाङ्कुशपाशपाणिवरुणा मारक्तवस्त्रावृताम् अम्बामम्बुजसन्निभां त्रिनयनां चन्द्रार्धचूडां भजेत्। लक्ष्मीशोभितवामभागममलां सिंहासने सुन्दरं सव्यं चक्रधरं च निर्भयकरं वामेन चापुम्बरं सर्पाधीशकृतान्तपत्रममलां त्र्यक्षां विषष्टोज्ज्वलं वन्दे देवमुनीन्द्रवान्दिवपदं लक्ष्मीनृसिंहं भजेत्। असतविषमघ्निं भावगम्यं प्रपन्नाम् अमृतममरवर्योनासि यस्सिन्धुमाभ्यं कपटयुवतिवेषो मोहयं यः सुरारीं तमहमुपस्रवानां कामपूरन्नतोऽस्मि। तप्तस्वर्णविभां शशाङ्कमुकुटां वन्दे चतुर्भिर्करैः बिभ्राणामसि पात्रशूलडमरून् श्रींहालसां शाम्भवीं भक्ताभीष्टकराम्बुजेन्द्रदिपरां श्रीखड्गराजेश्वरीं
गंगाराधिन पादुकां प्रणमतां दारिद्र्यविध्वंसिनीं शङ्खचक्रगदायुक्तां वामहस्ते कुकुपिकां पादाभ्यां राहुदैत्यानां देवीं त्रैलोक्यमोहिनीं मोहिनी मोहनार्थाय मोहिनी मोहनाप्रिये मोहिनी तारणार्थाय मोहिनी राजते नमः। महालये महादुर्गे महाघोरपराक्रमे निवारये महादुःख पाहि मां करुणेश्वरे। क्षेत्रं वै निधिवासनाम कथितं तत्रैव देवः सदा स्त्रीरूपं धृतवां दिवौकहिते लोकः सदा पूज्यते। नेपथ्यं मुकुटं च भौतिकफलं भक्त्या सदा धार्यते। वामाङ्गे महालसा विभूषणयुता तस्मै नमो वैष्णवे। ध्यायेन्मोहिनीरूपिणीं भगवतीं सूर्याद्युतां गद्युतीं दिव्याम्भूषणभूषिताम्बरकरां पीताम्बरीं सुन्दरीं पीयूषां निजकुम्भहस्तकमलां नारायणी शोभनां भक्तानां प्रवरातटे स्थितिकरां श्री इष्टदान्योत्सुकाम् उद्यद्भानुसहस्रदीपवपुषां जाम्बूनदालं कृतां ब्रह्मेन्द्रादिसुरः स्वमौलिमुनिभिर्नीराजनं श्रीपदां भक्ताभीष्टफलप्रदां च दधतीं हस्तैश्चतुर्भिर्घटं शङ्खचक्रमसिञ्चराहुमथिनीं ध्यायेत् सदा मोहिनीं कान्ते कामिनि कालरात्रकमले कारुण्यपूर्णे कले मायामोहिनि मङ्गले मधुहरे महालयै मान्त्रके भर्गे भानि भवानि भक्तिसुरभिर्भाग्यैकलब्धे भये वन्दे विश्वस्रजे विघन्तुदहरे वन्दे विधे वैष्णवीं कल्हारोत्पलकैरवाम्बुजदलन् माकन्दसन्मञ्जरे कान्दण्डं करपङ्कजेन पधर्ते पुण्ड्रेक्षुदण्डोद्भवम् सौवर्णाङ्कुशपाशपाणिवरुणा मारक्तवस्त्रावृताम् अम्बामम्बुजसन्निभां त्रिनयनां चन्द्रार्धचूडां भजेत् लक्ष्मीशोभितवामभागममलां सिंहासने सुन्दरं सव्यं चक्रधरं च निर्भयकरं वामेन चापुम्बरं सर्पाधीशकृतान्तपत्रममलां त्र्यक्षां विषष्टोज्ज्वलं वन्दे देवमुनीन्द्रवान्दिवपदं लक्ष्मीनृसिंहं भजेत् असतविषमग्निं भावगम्यं प्रपन्नाम् अमृतममरवर्यो नासियः कपटयुवतिवेषो मोहयं यः सुरारीं तमहमुपस्रवानां कामपूरन्नतोऽस्मि तप्तस्वर्णविभां शशाङ्कमुकुटां वन्दे चतुरभिर्करैः बिभ्राणामसि पात्रशूलडमरून् श्रींहालसां शाम्भवीं भक्ताभीष्टकराम्बुजेन्द्रदिपरां श्रीखड्गराजेश्वरीं गंगाराधिन पादुकां प्रणमतां दारिद्र्यविध्वंसिनीं शङ्खचक्रगदायुक्तां वामहस्ते कुकुपिकां पादाभ्यां राहुदैत्यानां देवीं त्रैलोक्यमोहिनीं मोहिनी मोहनार्थाय मोहिनी मोहनाप्रिये मोहिनी तारणार्थाय मोहिनी राजते नमः। महालये महादुर्गे महाघोरपराक्रमे निवारये महादुःख पाहि मां करुणेश्वरे। क्षेत्रं वै निधिवासनाम कथितं तत्रैव देवः सदा स्त्रीरूपं धृतवां दिवौकहिते लोकः सदा पूज्यते। नेपथ्यं मुकुटं च भौतिकफलं भक्त्या सदा धार्यते। वामाङ्गे महालसा विभूषणयुता तस्मै नमो वैष्णवे। ध्यायेन्मोहिनीरूपिणीं भगवतीं
सूर्याद्युतां गद्युतीं दिव्याम्भूषणभूषिताम्बरकरां पीताम्बरीं सुन्दरीं पीयूषां निजकुम्भहस्तकमलां नारायणी शोभनां भक्तानां प्रवरातटे स्थितिकरां श्री इष्टदान्युत्सुकाम् उद्यद्भानुसहस्रदीपवपुषां जाम्बूनदालं कृतां ब्रह्मेन्द्रादिसुरः स्वमौलिमुनिभिर्नीराजनं श्रीपदां भक्ताभीष्टफलप्रदां च दधतीं हस्तैश्चतुर्भिर्घटं शङ्खचक्रमसिञ्चराहुमथिनीं ध्यायेत् सदा मोहिनीं कान्ते कामिनि कालरात्रकमले कारुण्यपूर्णे कले मायामोहिनि मङ्गले मधुहरे महालयै मान्त्रके भर्गे भानि भवानि भक्तिसुरभिर्भाग्यैकलब्धे भये वन्दे विश्वस्रजे विघन्तुदहरे वन्दे विधे वैष्णवीं कल्हारोत्पलकैरवाम्बुजदलन् माकन्दसन्मञ्जरे कान्दण्डं करपङ्कजेन पधर्ते पुण्ड्रेक्षुदण्डोद्भवम् सौवर्णाङ्कुशपाशपाणिवरुणा मारक्तवस्त्रावृताम् अम्बामम्बुजसन्निभां त्रिनयनां चन्द्रार्धचूडां भजेत् लक्ष्मीशोभितवामभागममलां सिंहासने सुन्दरं सव्यं चक्रधरं च निर्भयकरं वामेन चापुम्बरं सर्पाधीशकृतान्तपत्रममलां त्र्यक्षां विषष्टोज्ज्वलं वन्दे देवमुनीन्द्रवान्दिवपदं लक्ष्मीनृसिंहं भजेत् असतविषमग्निं भावगम्यं प्रपन्नाम् अमृतममरवर्यो नासियस्सिन्धुमभ्यं कपटयुवतिवेषो मोहयं यः सुरारीं तमहमुपस्रवानां कामपूरन्नतोऽस्मि तप्तस्वर्णविभां शशाङ्कमुकुटां वन्दे चतुर्भिर्करैः बिभ्राणामसि पात्रशूलडमरून् श्रींहालसां शाम्भवीं भक्ताभीष्टकराम्बुजेन्द्रदिपरां श्रीखड्गराजेश्वरीं गङ्गाराधिं पादुकां प्रणमतां दारिद्र्यविध्वंसिनीं शङ्खचक्रगदायुक्तां वामहस्ते कुकुपिकां पादाभ्यां राहुदैत्यानां देवीं त्रैलोक्यमोहिनीं मोहिनी मोहनार्थाय मोहिनी मोहनाप्रिये मोहिनी तारणार्थाय मोहिनी राजते नमः महालये महादुर्गे महाघोरपराक्रमे निवारये महादुःख पाहि मां करुणेश्वरे क्षेत्रं वै निधिवासनाम कथितं तत्रैव देवः सदा स्त्रीरूपं धृतवां दिवौकहिते लोकः सदा पूज्यते नेपथ्यं मुकुटं च भौतिकफलं भक्त्या सदा धार्यते वामाङ्गे महालसा विभूषणयुता तस्मै नमो वैष्णवे ध्यायेन्मोहिनीरूपिणीं भगवतीं सूर्याद्युतां गद्युतीं दिव्याम्भूषणभूषिताम्बरकरां पीताम्बरीं सुन्दरीं पीयूषां निजकुम्भहस्तकमलां नारायणी शोभनां भक्तानां प्रवरातटे स्थितिकरां श्री इष्टदान्युत्सुकाम् उद्यद्भानुसहस्रदीपवपुषां जाम्बूनदालं कृतां ब्रह्मेन्द्रादिसुरः स्वमौलिमुनिभिर्नीराजनं श्रीपदां भक्ताभीष्टफलप्रदां च दधतीं हस्तैश्चतुर्भिर्घटं शङ्खचक्रमसिञ्चराहुमथिनीं ध्यायेत् सदा मोहिनीं कान्ते कामिनि कालरात्रकमले कारुण्यपूर्णे कले मायामोहिनि मङ्गले मधुहरे महालयै मान्त्रके भर्गे भानि भवानि भक्तिसुरभिर्भाग्यैकलब्धे
भाग्यैकलब्धे भये। वन्दे विश्वस्रजे विघन्तुदहरे वन्दे विधे वैष्णवीं। कल्हारोत्पलकैरवाम्बुजदलन् माकन्दसन्मञ्जरे। कान्दण्डं करपङ्कजेन पधर्ते पुण्ड्रेक्षुदण्डोद्भवम्। सौवर्णाङ्कुशपाशपाणिवरुणा मारक्तवस्त्रावृताम्। अम्बामम्बुजसन्निभां त्रिनयनां चन्द्रार्धचूडां भजेत्। लक्ष्मीशोभितवामभागममलां सिंहासने सुन्दरं। सव्यं चक्रधरं च निर्भयकरं वामेन चापुम्बरं। सर्पाधीशकृतान्तपत्रममलां त्र्यक्षां विषष्टोज्ज्वलम्। वन्दे देवमुनीन्द्रवान्दिवपदं लक्ष्मीनृसिंहं भजेत्। असतविषमघ्निं भावगम्यं प्रपन्नाम् अमृतममरवर्योनासि यस्सिन्धुमाभ्यं। कपटयुवतिवेषो मोहयं यः सुरारीं तमहमुपस्रवानां कामपूरन्नतोऽस्मि। तप्तस्वर्णविभां शशाङ्कमुकुटां वन्दे चतुर्भिर्करैः। बिभ्राणामसि पात्रशूलडमरून् श्रींहालसां शाम्भवीं। भक्ताभीष्टकराम्बुजेन्द्रदिपरां श्रीखड्गराजेश्वरीं। गङ्गाराधिं पादुकां प्रणमतां दारिद्र्यविध्वंसिनीं। शङ्खचक्रगदायुक्तां वामहस्ते कुकुपिकां पादाभ्यां राहुदैत्यानां देवीं त्रैलोक्यमोहिनीं। मोहिनी मोहनार्थाय मोहिनी मोहनाप्रिये। मोहिनी तारणार्थाय मोहिनी राजते नमः। महालये महादुर्गे महाघोरपराक्रमे निवारये महादुःख पाहि मां करुणेश्वरे। क्षेत्रं वै निधिवासनामकथितं तत्रैव देवः सदा। स्त्रीरूपं धृतवां दिवौकहिते लोकः सदा पूज्यते। नेपथ्यं मुकुटं च भौतिकफलं भक्त्या सदा धार्यते। वामाङ्गे महालसा विभूषणयुता तस्मै नमो वैष्णवे। श्रीमोहिनीराजस्तोत्रम् श्रीविष्णोर्पणमस्तु।